शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्रीमहागणपतिसहस्रनामस्तोत्रम्। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोधरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्भः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानो पुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धिः सिद्धिविनायकः अभिज्ञस्तुम्भुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः सम्मितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धु सलिलः पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिधः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहतदैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातस्वर्णमुञ्च मेखली दुर्निमित्तहृत् द्वस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधी वासो वीरासनाश्रयः पीताम्बरः खण्डरथः खण्डवैशङ्खसंस्थितः चित्राङ्गश्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिर्ध्वजी देवदेव स्मरः प्राण दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्रजिनाम्बरः इच्छाशक्तिभवो देव त्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भु कोपः शम्भुहास्यभूः शम्भुतेजा शिवा शोकहारी गौरी सुखावहः उमङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योम भालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमिषोऽग्न्यर्कसोमधृक् गिरीन्द्रैकरदो धर्मा धर्मोष्ठः सामबृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांस सोमार्क घण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः। कुक्षिस्थयक्षगन्धर्व रक्षः किन्नरमानुषः। पृथ्वीकटिसृष्टिलिङ्गः शैलरुर्धस्रजानुकः। पातालजङ्घो मुनिपात् कालाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकार्णिकाशाली वियत्केली सरोवरः। सद्भक्तध्याननिगडः पूजावारिनिवारितः। प्रतापी काश्यपो मन्ता गणको विष्टपीबली। यशस्वी धार्मिको जेता प्रथमः प्रथमेश्वरः। चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भागदो भूषितासनः। सकामदायिनी पीठस्फुरद् उग्रासनाश्रयः। तेजोवती शिरोरत्नं सत्यनित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः। लिपिपद्मासनाधरो वह्निधामत्रयालयः। उन्नतप्रपदो गूढ गुल्पः संवृतपार्ष्णिकः। पीनजङ्घश्लिष्टजानुस्थूलोरुः प्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कुम्भकण्ठो लम्भोष्ठो लम्भनासिकः। भग्नवामरदस्तुङ्ग सव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयशूर्पकर्णो निबीडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिनिरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराम्बन्धः सर्पराजोत्तरच्छदः। रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधरः श्वेतमालाविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम्। सर्वदेववरशार्ङ्गी बीजपूरी गदाधरः। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः। इक्षुचापधरशूली चक्रपाणेः सरोजभृत्। पाशीधृतोत्फलशाली मञ्जरीभृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञान मुद्रावान् मुद्गरायुधः। पूर्णपात्री कम्बुधरो विद्रुताङ्कुशमूलकः। करस्ताम्रफलश्च्यूत कलिकाभृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः। रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः। महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः। आमोदमोदजननः सम्प्रमोदप्रमोदनः। संवर्धितमहावृद्धिरुद्धिसिद्धिप्रवर्धनः। दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदद्रवः। विघ्नकृन्निम्नचरणो द्राविणीशक्तिसत्कृतः। तीव्राप्रसन्ननयनो ज्वालिनी पालितैकधृक्। मोहिनी मोहनो भोग दायिनी कान्तिमण्डनः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुधारा मदोन्नादो महाशङ्खनिधिप्रियः। नमद्वसुमती माली महापद्मनिधिः प्रभुः। सर्वसद्गुरुसंसेव्य शोचिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्र शिखः पवननन्दनः। प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक्। ऐरावतादि सर्वाशा वारणो वारणप्रियः। वज्राद्यास्त्रपरिवारो गणचण्डसमाश्रयः। जया जयपरिकरो विजया विजयावहः। अजयार्चितपादाब्जो नित्यानन्दवनस्थितः। विलासिनीकृतोल्लासः सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी पालनः काम कामिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुम्भीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धीकृतावासो मदघूर्णितलोचनः। उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिहतिरच्युतो मृतमक्षरः। अप्रतर्क्यो क्षयो जप्यो नाधारो नामयो मलः। अमेयसिद्धिरद्वैतम् अघोरोऽग्निसमाननः। अनाकारोऽब्धिभूम्यग्नि फलग्नो व्यक्तलक्षणः। आधारपीठमाधार आधाराध्येयवर्जितः। आखुकेतन आशापूरक आखो महारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेखश्रीर्इक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीर्इन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलमण्डितः। इद्मप्रिय इडाभाग इडावानिन्दिराप्रियः। इक्ष्वाकु विघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशान मौलिरीशान ईशान प्रिय इतिहा। ईशनात्रयकल्पान्त ईहा मात्रविवर्जितः। उपेन्द्र उडुभृन्मौलेर्उडुनाथ करप्रियः। उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः। ऊर्जस्वानुष्मलमद ऊहापोह दुरासदः। ऋग्यजुस्सामनयन ऋद्धिसिद्धिसमर्पकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तश्रीर्विमुखार्चानां लूथा विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः। ऐश्वर्यानिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतसमान्ननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौदत्य धैर्य औन्नत्यर्नः समः। अङ्कुशसुरनागानाम् अङ्कुशाकारसंस्थितः। असमस्तविसर्गान्त पदेषु परिकीर्तितः। कमण्डलूधरः कल्पः कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारः कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत्। खर्वखड्गप्रियखड्गः कान्तान्तस्थकनिर्मलः। खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः। गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुह्यगमनिरूपितः। गुहाशयो गुढाब्धिस्थो गुरुगम्यो गुरुर्गुरुः। घण्टाघर्घरिकामाली घटकुम्भो घटोधरः। ओङ्कारावाच्यो ङाकारो ओङ्काराकारशुण्ठभृत्। चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिश्चर्वणलालसः। छन्दश्छन्दोद्भवच्छन्दो दुर्लक्ष्यश्छन्दविग्रहः। जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः। जप्यो जपपरो जाप्यो जिह्वासिंहासनप्रभुः। स्रवद्गण्डोलसद्धान झङ्कारी भ्रमराकुलः। टङ्कारास्फारसम्रावश् टङ्कारमणिनूपुरः। ठद्वयी पल्लवान्तस्थ सर्वमन्त्रेषु सिद्धितः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानीनादमुदितो ढौङ्को ढुण्ढिविनायकः। तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थानुस्थानुप्रियस्थाता स्थावरं जङ्गमं जगत्। दक्षयज्ञप्रमथनो दाता दानं दमोदया। दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्ना भ्रमालो दैत्यावारणदारणः। दंष्ट्रालग्नद्वीपघटो देवार्थनृगजाकृतिः। धनं धनपतेर्बन्धुर्धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्या नित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदं। परात्परः पशुपतेः पशुपाशविमोचनः। पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः। पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः। प्रमाणप्रत्ययातीतः प्रणतार्थी निवारणः। फणिहस्तः फणिपथिः भूत्कारः फणितप्रियः। बाणार्चिताङ्घ्रियुगलो बालकेलीकुतूहली। ब्रह्म ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोग दाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः। मेखला ईश्वरो मन्दगतिर्मन्दनिभीक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञ गोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्ढुकप्रियः। लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतो मुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः। शब्दब्रह्म शमप्राप्य शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शम्भरेश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधार षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषज भेषजम्। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः। सिन्दूरीतमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनः स्वयं वेद्य स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पं सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभृक्। हव्यं हुतप्रियो हृष्टो हृल्लेखा मन्त्रमध्यकः। क्षेत्राधिपः क्षमा भर्ता क्षमा क्षमपरायणः। क्षिप्रक्षेमकरः क्षेमा नन्दक्षोणीसुरद्रुमः। धर्मप्रधोऽर्थधक्खाम धाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीरश्रीपदो विजयप्रदः। सर्ववश्यकरो गर्भ दोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोक हारि दौर्भाग्यनाशनः। प्रतिवादी मुखस्तम्भो हृष्टचित्तप्रसादनः। पराभिचारशमनो दुःखः बन्धमोक्षदः। लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परक्षणः। घटीमुहूर्तः प्रहरो दिवानक्तमहर्निशं। पक्षो मासर्त्वयनाब्ध युगं कल्पो महालयः। रशिस्तारातीर्थियोगो वारः करणमंशकं। लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दः कवीर्जीवो बुधो भौमः शशी रविः। कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं जगत्। भूरापोऽग्निर्मरुद्व्योमा हुङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्ति सदाशिवः। त्रिदशा पितरः सिद्धा यक्षा रक्षांसि किन्नराः। सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः। समुद्रा सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योगं पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गन्धर्वं काव्यनाटकम्। वैखानसं भागवतं मानुषं पाञ्चरात्रकं शैवं पाशुपतं काला मुखं भैरवशासनम्। शाक्तं वैनायकं सौरं जैनमार्हत संहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षसुखं भोगो योगः सत्यमनुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रौषट् वौषट् वषन्नमः। ज्ञानं विज्ञानमानन्दो बोधः संवित् समो समः। एक एकाक्षराधारा एकाक्षरपरायणः। एकाग्रधीरेकवीर एकोनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरुदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयात्तिगः। त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकाधीस्त्रिशक्तिशस्त्रिलोचनः। चतुर्विधवचो वृत्ति परिवृत्ति प्रवर्तकः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिखात्मकः। षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः। षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरीवर्गविध्वंसी षडूर्मी भयभञ्जनः। षट्तर्कधूरः षट्कर्मा षड्गुणः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः। सप्तछन्दो निधिः सप्त होत्रः सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः। सप्तछन्दो मोदमदः सप्तछन्दो मखप्रभुः। अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभृत् अष्टपत्राम्बुजासनः। अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः। अष्टपीठोपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योष्ट वसुवन्द्योष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविःप्रियः। अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः। नवनागासनाध्यासी नवनिध्यनुशासितः। नवद्वारपुरावृतो नवद्वारानिकेतनः। नवनाथ महानाथो नवनागविभूषितः। नवनारायणस्तुल्यो नवदुर्गानिषेवितः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः। द्वादश द्विदशाष्टादि दोर्दण्डास्त्रिनिकेतनः। त्रयोदशभिधा भिन्नो विश्वे देवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः। चतुर्दशाद्य विद्याढ्यश्चतुर्दश जगत्पतिः। साम पञ्चदशः पञ्च दशी शीतांशुर्निर्मलः। तिथि पञ्चदशाकारस्तिथ्या पञ्चदशार्चितः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्त दश सप्तदशाक्षरः। अष्टादश द्वीपपतिरष्टादश पुराणकृत्। अष्टादशौषधी सृष्टिरष्टादश विधिस्मृतः। अष्टादश लिपिव्यष्टि समष्टि ज्ञानकोविदः। अष्टादशान्न सम्पत्तिरष्टादश विजातिकृत्। एकविंशः पुमानोक विंशत्यङ्गुलिपल्लवः। चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशति तारेशः सप्तविंशति योगकृत्। द्वात्रिंशद्भैरवाधीशः चतुर्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः। पञ्चाशद्विष्णुशक्तिशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणी त्रिषट्याक्षरसंश्रयः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। चतुष्षष्टि महासिद्धि योगिनी वृन्दवन्दितः। नमदेकोन पञ्चाशन् मरुद्वर्गनिरर्गलः। चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः। अष्टषष्टि महातीर्थ क्षेत्रभैरववन्दितः। चतुर्नवति मन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीखः शतमखः शतधारावरायुधः। सहस्रपद्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्ष बलापहः। दशसाहस्रफणिभृत् फणिराजकृतासनः। अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः। लक्षाधारः प्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः। चतुरशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशु निर्मलः। शिवोद्भवाद्यष्टकोटि वैनायकधुरन्धरः। सप्तकोटि महामन्त्र मन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुर श्रेणी प्रणतपादुकः। अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः। अनन्तनामनन्तश्रीरनन्तोऽनन्तसौख्यदः। अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः। अनन्तमुनिसंस्तुत ॐ नम इति। इति श्रीगणेशसहस्रनामस्तोत्रं सम्पूर्णम्।